ॐ नमसहस्रसूरेक्षयाय श्रीकण्ठानादिरूपाय पुरुषाय पुरभूताय ऐं व्यापिने महेश्वराय जगतः सृष्टिकारिणे ईशानाय सर्वव्यापिने महाघोरातिघोराय ॐ ॐ ॐ प्रभवम दर्शय दर्शय ओम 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 हिला हिला ओम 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 वितज्जे बंध बंधा मथ मथा रमथ प्रमथ वेदवम सय ग्रसग्रस ग्रस पिव नाशय नाशय त्रासय त्रासय विदारज विदारज मम खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघौघराशि संवर्तकविद्वन्तकपरदिने देव्यकनकाभो गृहविकचमालाधारिणी परमेश्वरी प्रिये छिन्दि छिन्दि विद्रावज विद्रावज देवी पिशाच नागासुर गरुणा किन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपाला स्तम्भय स्तम्भय कीलय कील घातय घातय विश्वमूर्ति महातेजसे हुम सहा मम स्तंभय स्तंभय ओम हुम सह मम शत्रूण मुखम स्तंभय ओम हुम सह मम हस्तो स्तंभय स्तंभय ओम हुम सह मम शत्रूं पादो स्तंभय स्तंभय ॐ हंसः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भय स्तम्भय स्थानं कीलय कीलय ग्रामं कीलय कीलय मण्डलं कीलय कीलय देशं कीलय कीलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरु ॐ ॐ ं अं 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 हुं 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 खं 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 फट् स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां कुरु कुरु हुं सः जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं श्रीं नारसिंही ममोदरं रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं श्रीं इन्द्राणी मम नाभिं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम गृह्यं रक्ष रक्ष हुं स्वाहा ॐ नमो भगवती उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणे खट्वाङ्गकपालवज्रांसि धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रसग्रस ॐ ह्रीं ह्रीं फट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराय नमो नमः ॐ नमसहस्रसूरेक्षयाय श्रीकण्ठानादिरूपाय पुरुषाय पुरहताय ऐं महासुखयव्यापिने महेश्वपराय जगतः सृष्टिकारिणे ईशानाय सर्वव्यापिने महाघोराति घोराय ओम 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 प्रभवम दर्शय दर्शय ओम, ओम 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 हिला हिला ओम ओम ओम, ओम वित्तज्जुभे बंध बंध मथ मथ प्रमथ प्रमथ विध्वंसय विध्वंसय ग्रस ग्रस पिब पिब नाशय नाशय त्रासय त्रासय विदारज विदारज मम शत्रुं खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघौ गराशि संवरतकविद्वन्तकपरदिनि दिव्यकनकाभो गृहविकच मालाधारिणि परमेश्वरी प्रिये छिन्दी छिन्दी विद्रावय विद्रावय देवी पिशाच नागासुर गरुण चिन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपाला स्तम्भय स्तम्भय कीलय कीलय घातय घातय विश्वमूर्तिमहातेजसे ॐ हुं सः मम शत्रूणां विद्यां स्तम्भय स्तम्भय ॐ हुं सः मम शत्रूणां मुखं स्तम्भय स्तम्भय ॐ हुं सः मम शत्रूणां हस्तौ स्तम्भय स्तम्भय ं सः मम शत्रूणां पादौ स्तम्भय ॐ सः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भय स्थानं कीलय किलय ग्रामं कीलय कीलय मण्डलं कीलय कीलय देशं कीलय कीलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरु फट्सवाहा ॐ अं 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 हुं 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 खं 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 फट्स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां गुरुकुरु हुं सः जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणी मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं श्रीं नारसिंही ममोदरं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं इन्द्राणी मम नाभिं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम गृह्यं रक्ष हुं स्वाहा ॐ नमो भगवते उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणि वज्रां धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रस ग्रस ॐ ह्रीं ह्रीं भट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराय नमो नमः ॐ नमसहस्रसूरे क्षयाय श्रीकण्ठानादिरूपाय पुरुषाय पुरहूताय ऐं महासुखयव्यापिने महेश्वराय जगतः सृष्टिकारिणे ईशानाय सर्वव्यापिने महाघोरातिघोराय ॐ ॐ प्रभवं दर्शय दर्शय ॐ ॐ ॐ हिल हिल ॐ ॐ ॐ वित्तज्जुह्वे बन्ध बन्ध मथ मथ प्रमथ प्रमथ विध्वंसय विध्वंसय ग्रस पिब पिब नाशय नाशय त्रासय त्रासय विदारज विदारज मम शत्रुं खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघो गराशि संवर्तकविद्वन्तकपरदिनी देव्यकनकाभो गृहविकचमालाधारिणी परमेश्वरी प्रिये छिन्दी छिन्दी विद्रावय विद्रावय देवी पिशाच नागासुर गरुण किन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपालान् स्तम्भय स्तम्भय कीलय कीलय घातय घातय महातेजसे ॐ सः मम शत्रूणां विद्यां स्तम्भयस्तम्भय ॐ सः मम शत्रूणां मुखं स्तम्भयस्तम्भय ॐ सः मम शत्रूणां हस्तौ स्तम्भय स्तम्भय ॐ सः मम शत्रूणां पादौ स्तम्भयस्तम्भय ॐ सः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भयस्तम्भय स्थानं कीलय कीलय ग्रामं कीलय किलय मण्डलं कीलय किलय देशं गीलय कीलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरुपट्सवाहा ॐ खं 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 फट् स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां गुरुकुरु हुं सहा जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं नारसिंही ममोदरं रक्ष रक्षरक्षहुं स्वाहा ॐ ह्रीं ह्रीं इन्द्राणी मम नाभिं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम गृह्यं रक्ष हुं स्वाहा ॐ नमो भगवते उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणि खट्वाङ्गकपालवज्रांसि धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रस ग्रस ॐ ऐं ह्रीं ह्रीं फट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराय नमो नमः ॐ नम सहस्रसूरे क्षयाय श्रीकंठानदीय पुषाय पुहताय ऐ महासुखव्या महेश जगत सृष्टिकारिणे ईशानयव्या महाघोरातिघोराय ओ प्रभवं दर्शय दर्शय ॐ ॐ ॐ हिल हिल ॐ ॐ ॐ वित्तज्जुह्वे बन्ध बन्ध मथ मथ प्रमथ प्रमथ विध्वंसय विध्वंसय ग्रस पिब पिब नाशय नाशय त्रासय त्रासय विदारज विदारज मम शत्रुं खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघौघराशि परदिनी देव्यकनकाभो गृहविकचमालाधारिणि परमेश्वरी प्रिये छिन्दि छिन्दि विद्रावय विद्रावय देवी पिशाच नागासुर गरुणा किन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपाला स्तम्भय स्तम्भय कीलय कीलय घातय घातय महातेजसे ॐ ं सः मम शत्रूणां विद्यां स्तम्भय ॐ सः मम शत्रूणां मुखं स्तम्भय ॐ सः मम शत्रूणां हस्तौ स्तम्भय ॐ सः मम शत्रूणां पादौ स्तम्भय ॐ सः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भय स्थानं कीलय कीलय ग्रामं कीलय कीलय मण्डलं कीलय कीलय देशं गीलय किलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरु फट्सवाः ॐ ॐ अं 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 हुं खं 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 फट् स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां गुरुकुरु हुं सः जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं नारसिंही ममोदरं रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं इन्द्राणी मम नाभिं रक्ष रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम गेह्यं रक्ष हुं स्वाहा ॐ नमो भगवते उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणि खटवाङ्गकपालवज्रांसि धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रस ग्रस ॐ ऐं ह्रीं ह्रीं फट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराय नमो नमः ॐ नमसहस्रसूरेक्षयाय श्रीकण्ठानादिरूपाय पुरुषाय पुरहताय ऐं महासुखयव्यापिने महेश्वराय जगतः सृष्टिकारिणे ईशानाय सर्वव्यापिने महाघोरातिघोराज ॐ भवं दर्शय दर्शय ॐ ॐ ॐ हिल हिल ॐ ॐ ॐ वित्तज्जुह्वे बन्ध बन्ध मथ मथ प्रमथ प्रमथ विध्वंसय विध्वंसय ग्रस पिब पिब नाशय नाशय त्रासय त्रासय विदारज विदारज मम शत्रुं खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघौघराशि संवर्तकविद्वन्तकपरदिनि देव्यकनकाभो गृहविकचमालाधारिणि परमेश्वरी प्रिये छिन्दि छिन्दि विद्रावय विद्रावय देवी पिशाच नागासुर गरुणा किन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपाला स्तम्भय स्तम्भय कीलय कीलय घातय घातय महातेजसे ॐ ं सः मम शत्रूणां विद्यां स्तम्भय ॐ सः मम शत्रूणां मुखं स्तम्भय ॐ सः मम शत्रूणां हस्तौ स्तम्भय ॐ सः मम शत्रूणां पादौ स्तम्भय ॐ सः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भय स्थानं कीलय कीलय ग्रामं गीलय कीलय मण्डलं गीलय किलय देशं गीलयकीलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरु फट्सवाः ॐ ॐ अं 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 हुं खं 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 फट् स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां कुरु कुरु हुं सहा जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं नारसिंही ममोदरं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं इन्द्राणी मम नाभिं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम रक्ष रक्षरक्षहुं स्वाहा ॐ नमो भगवते उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणि खट्वाङ्गकपालवज्रांसि धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रस ग्रस ॐ ह्रीं ह्रीं भट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराय नमो नमः ॐ नमसहस्रसूरे क्षयाय श्रीकण्ठानादिरूपाय पुरुषाय पुरहूताय ऐं महासुखयव्यापिने महेश्वराय जगतः सृष्टिकारिणे ईशानाय सर्वव्यापिने महाघोरातिघोराय ॐ ॐ प्रभवं दर्शय दर्शय ॐ ॐ ॐ हिल हिल ॐ ॐ ॐ वित्तज्जुह्वे बन्ध बन्ध मथ मथ प्रमथ प्रमथ विध्वंसय विध्वंसय ग्रस पिब पिब नाशय नाशय त्रासय त्रासय विदारज विदारज मम शत्रुं खाहि खाहि मारज मारज मां सपरिवारं रक्ष रक्ष करकुम्भस्तनि सर्वद्रवेभ्यः ॐ महामेघौघराशि संवर्तकविद्वन्तकपरदिनि देव्यकनकाभो गृहविकचमालाधारिणी परमेश्वरी प्रिये छिन्दि छिन्दी विद्रावज विद्रावज देवी पिशाच नागासुर गरुणा किन्नर विद्याधर गन्धर्व यक्ष राक्षस लोकपाला स्तम्भय स्तम्भय कीलय कीलय घातय घातय महातेजसे ॐ ं सः मम शत्रूणां विद्यां स्तम्भय ॐ सः मम शत्रूणां मुखं स्तम्भय ॐ सः मम शत्रूणां हस्तौ स्तम्भय ॐ सः मम शत्रूणां पादौ स्तम्भय ॐ सः मम शत्रूणां गृहागतकुटुम्बमुखानि स्तम्भय स्थानं कीलय कीलय ग्रामं कीलय किलय मण्डलं कीलय किलय देशं कीलय किलय सर्वसिद्धिमहाभागे धारकस्य सपरिवारस्य शान्तिं गुरुगुरुपट्सवाः ॐ ॐ ॐ ॐ ॐ उम ॐ उम अम् ं खं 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 फट् स्वाहा जय प्रत्यङ्गिरे धारकस्य सपरिवारस्य मम रक्षां कुरु कुरु हुं सः जय जय स्वाहा ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरे रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं वैष्णवी मम कण्ठं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्षहुं स्वाहा ॐ ऐं ह्रीं श्रीं नारसिंही ममोदरं रक्षरक्षहुं स्वाहा ॐ ऐं ह्रीं ह्रीं इन्द्राणी मम नाभिं रक्ष रक्ष हुं स्वाहा ॐ ऐं ह्रीं ह्रीं चामुण्डे मम गृह्यं रक्ष हुं स्वाहा ॐ नमो भगवते उच्चिष्टचाण्डालिनी त्रिशूलवज्राङ्कुशधरे मांसभक्षिणि खट्वाङ्गकपालवज्रांसि धारिणि दह, दह दह धम धम सर्वदुष्टान् ग्रस ग्रस ॐ ऐं ह्रीं ह्रीं फट् स्वाहा ॐ श्रीकालीप्रत्यङ्गिराजे नमो नमः